निनंदक सौंदर्यरत्क निर्दूता किल दोषपावन करी प्रत्यक्ष महेश्वरी प्रालायाचल वंशपावन करी काशीपुराधी देहि करी मातान्नपूर्णेश्वरी नानारत्नविचित्रभूषणकरी हेमाम्बराडम्बरी मुक्ताहारविडम्बमानविलसद्वक्षोजकुम्भान्तरी काश्मीरागरु वासिताङ्गरुचिरा काशीपुराधीश्वरी भिक्षान् देहि कृपावलम्बनकरि मातान्नपूर्णेश्वरी योगानन्दकरी करि धर्मैकनिष्ठाकरि चन्द्राकानलभासमानलहरि त्रैलोक्यरक्षाकरी। सर्वैश्वर्य करि काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी कैलाचाचलकन्दरायलकरी गौरी ह्युमाशङ्करी कौमारी निगमार्धगोचरकरी ह्योङ्कारबीजाक्षरी मोक्षद्वारकवाटपाटनकरी का काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी दृश्यादृश्यविभूतिवाहनकरी ब्रह्माण्डभाण्डोदरी लीलानाटकसूत्रखेलनकरी विज्ञानदीपाङ्कुरी श्रीविश्वेशमनःप्रसादनकरी काशीपुराधीश्वरी भिक्षान् देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी आदिक्षान्तसमस्तवर्णनकरि शम्भुप्रिया शाङ्करी काश्मीर त्रिपुरेश्वरी त्रिनयनी विश्वेश्वरी शर्वरी स्वर्गद्वारकवाटपाटनकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी उर्वी सर्वजनेश्वरी जयकरी माता कृपासागरी नारीनीलसमानकुन्तलधरी नित्यान्नदानेश्वरी साक्षान्मोक्षकरी सदाशुभकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी देवी सर्वविचित्ररत्नरचिता दाक्षायणी सुन्दरी वामा प्रियकरी सौभाग्यमाहेश्वरी भक्ताभीष्टकरी शुभकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरि मातान्नपूर्णेश्वरी चन्द्रार्कानलकोटिकोटिसदृशी चन्द्रांशुबिम्बाधरी चन्द्रार्काग्निसमानकुण्डलधरी चन्द्रार्कवर्णेश्वरी माला पुस्तकपाशकापाशशाङ्कुशधरी काशीपुराधीश्वरी भिक्षान् देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी क्षत्रत्राणकरी महाभयहरि माता कृपासागरी सर्वानन्दकरि सदाशिवकरि विश्वेश्वरी श्रीधरी दक्षाक्रन्दकरी निरामयकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्भनकरी मातान्नपूर्णेश्वरी माता अन्नपूर्णेश्वरी माता अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिज्यद्धं भिक्षां देही च पार्वती माता च पार्वती देवी पिता देवो महेश्वर बन्धवा शिव भक्तश्च स्वदेशो भवनत्रयम् इति श्रीमत् परमहंस परिव्राजक आचार्यस्य श्री गोविंद भगवत पूज्य पाद शिष्यस्य भगवद कृतौ अन्नपूर्णा स्तोत्रं सम्पूर्णम्